नमस्ते। आरम्भं नायमधिगम्य कृत्स्नं व्याकरणं चोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्ति परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवं गतदिवसे वयं तत्र कर्तुरीप्सिततमं कर्म इति विषयम् आरब्धवन्तः। कर्तुरीप्सिततमं कर्म इत्यत्र वयं तस्य कृपया सर्वे म्यूट् कुर्वन्तु कृपया। तत्र कानिचन उदाहरणानि अपि वयं दृष्टवन्तः। तत्र ह्यस्तनवर्गस्य किञ्चित् वयं पुनस्मरणं पश्यामः चेत् ह्यः वयं कर्तृकारकविषये तदनन्तरं कर्मकारकविषये तदनन्तरं पुनः तस्मिन् तत्र धातूनां धातोः अर्थः इत्यादि विषये च वयं ह्यः चर्चां कृतवन्तः। तदनन्तरं पुनः कारकाणां किञ्चित् वयं प्रयत्नं कृतवन्तः तस्य अवगमनाय। तत्र कथं कर्तुरीप्सिततमं कर्म इत्यस्य प्रयोगः तस्य साधुत्वं कथमस्ति इति वयं दृष्टवन्तः। तावत्पर्यन्तं वयं ह्यः दृष्टवन्तः। अद्य वयं ततः अग्रे गच्छामः। अद्य एवमस्ति, प्रथमं यदा ह्यस्तनविषयस्य किञ्चित् अनुवर्तनं कुर्मः तदनन्तरम् अग्रे गच्छामः। अहं स्क्रीन् शेर् करिष्यामि। रैट्, एतद् वयं ह्यः दृष्टवन्तः। इतः अस्माभिः अग्रे गन्तव्यम्। एतत् सर्वम् अस्माभिः ह्यः दृष्टम्। एतावत्पर्यन्तं वयं ह्यः दृष्टवन्तः। यदा सूतः तण्डुलं पचति, अत्र पच धातोः अर्थः विक्लित्ति तदनुकूलक्रिया च इति वयं चर्चां कृतवन्तः। तदनन्तरं तत्र कथम् इदं मनसि आकलनीयम् एतावत्पर्यन्तं वयं चर्चां कृतवन्तः। अत्र सूतः पाकक्रियां निर्वर्तयति। तण्डुले विक्लित्तिरूपः विकारः जायते। सो पाकक्रियया तण्डुले विक्लित्तिरूपः विकारः, विक्लित्तिरूपं फलं जायताम् इति इच्छया एव सूतः प्रवर्तते इति एकम् उदाहरणम् उक्तम्। इदानीं पश्यतु, द्वितीयम् उदाहरणमस्ति, बालः ग्रामं गच्छति इति अस्ति। तत्रापि वयम् एतस्य कथं समन्वयं कर्तुं शक्नुमः इति कर्तुरीप्सिततमं कर्म इति। अत्र गम धातु, गच्छति इति क्रियापदं, गम धातु, गम धातोः अर्थः संयोगरूपं फलम् इति एकः अर्थः, तदनुकूल व्यापारः च। वयं पुनः स्मरामः, वयं जानीमः यत् तत्र विषयद्वयं भवति। किं किं भवति? फलं भवति, अनन्तरं व्यापारः च भवति। तर्हि संयोगरूपं फलं, तदनुकूल व्यापारः च। गमनक्रियायाः आश्रयः बालः, व्यापाराश्रयः बालः अस्ति, कर्ता। अतः बालः कर्ता स्पष्टं। तदनन्तरं किमस्ति? कर्तुः बालस्य गमन इति क्रिया अस्ति, व्यापारः अस्ति। कर्तुः बालस्य गमनक्रियाजन्य संयोगरूपे फलेन सम्बद्धुम् इष्यमाणः ग्रामः। पश्यतु, सम्बद्धः कुत्र भवति? ग्रामेण सह भवति। कर्ता तस्य व्यापारः गमनव्यापारः,
तत्र किमस्ति तेन संयोगरूपं फलं भवति गमनक्रियाजन्य संयोगरूपफलेन सम्बद्धुम् इष्यमाणः ग्रामः सः ग्रामं प्रति गच्छति तर्हि तस्य इष्यमाणः अस्ति ग्रामः अतः ग्रामः कर्म भवति तर्हि गमनम् इत्यस्य कः अर्थः गमनं नाम पूर्वदेशस्य त्यागः उत्तरदेशस्य प्राप्तिः इति गमनम् इत्यस्य अर्थः पूर्वदेशस्य त्यागः उत्तरदेशस्य प्राप्तिः बालः स्वगमनेन तत्र किं करोति ग्रामे स्वसंयोगो भवतु इति इच्छति संयोगः तत्र ग्रामेण सह भवतु इति इच्छति इति तदेव ग्रामं गच्छति इत्यस्य अर्थः तर्हि अत्र ग्रामः किं भवति फलाश्रयः भवति फलाश्रयः भवति इति कृत्वा बालः कर्म भवति तत् कर्तृप्सितमं कर्म इति कर्म भवति कर्मकारकं भवति इतोपि अपरं पश्यतु अत्र चैत्रः चैत्रः कूपं खनति इति प्रयोगः वाक्यं चैत्रः कूपं खनति तत्र किमस्ति खन धातुः अस्ति खनति इति अस्ति खनति इत्युक्ते अवधारणं करोति इत्यर्थः खन धातोः कः अर्थः तत्र अवधारणम् अस्ति अवधारणरूपं फलम् अस्ति तस्य अवधारणरूपं फलम् अस्ति तदनुकूलः व्यापारः च तदनुकूलः व्यापारः च तर्हि खननक्रियायाः तत्र किमस्ति तदनुकूल खननक्रियायाः आश्रयः चैत्रः तस्मात् चैत्रः कर्ता कर्तुः चैत्रस्य खननक्रियया तत्र किं भवति खननक्रियाजन्य अवधारणरूप फलेन सम्बद्धुम् इष्यमाणः कूपः एवं वाक्यार्थविचारः करणीयः तस्य शब्दबोधः एवं भवति कर्तुः चैत्रस्य किं भवति खननक्रिया खनन अवधारणं खननक्रियाजन्य अवधारणरूपफलेन सम्बद्धुम् इष्यमाणः कूपः अतः अत्र कूपः कर्म भवति चैत्रः कूपं खनति इति पुनः इतोपि अपरमेकम् अत्र पश्यतु भक्तः हरिं भजति इति उदाहरणमस्ति भक्तः हरिं भजति इति अस्ति अत्र भज धातुः अस्ति भज धातोः अर्थः अस्ति तुष्टिरूपं फलं तुष्टिः फलमस्ति तुष्टिरूपं फलमस्ति तत्र तदनन्तरं तत्र किमस्ति तुष्टिरूपं फलमस्ति तथा तदनुकूलक्रिया च तुष्टिरूपं फलं तदनुकूलक्रिया च अतः भजनं भजति इत्युक्ते कस्यचित् तुष्टि भवतु इति कृत्वा भजनं करोति खलु तर्हि भजनक्रियायाः आश्रयः भक्तः अस्ति अतः भक्तः कर्ता भवति कर्तुः किं भक्तस्य भजनक्रियाजन्य तुष्टिरूपफलेन सम्बद्धुम् इष्यमाणः हरिः तत्र सम्बन्धः हरिणा सह भवति भजनक्रिया तेन यज्जन्यमानं तत्र तुष्टिरूपं फलमस्ति तत् कुत्र भवति तुष्टि तु हरौ भवति फलेन सम्बद्धुमिष्यमाणः हरिः हरिः इति कृत्वा हरिः अस्मिन् वाक्ये कर्म भवति भजनं नाम किमस्ति पूजनादि परिचरणात्मिका क्रिया भजनं नाम किमस्ति भजनस्य विवरणं करोति पूजनादि परिचरणात्मिका क्रिया तत्र किमस्ति परिचरणात्मिका क्रियां भक्तः करोति परिचरणात्मिकां क्रियां भक्तः करोति तया परिचरणात्मकक्रियया कुत्र तुष्टिः भवति हरौ तुष्टिः भवति हरौ तुष्टिः भवति भक्तः भजनक्रियया हरौ तुष्टिरूपं फलं भवतु इति इच्छया खलु प्रवर्तते अर्थात् तत्र एवमस्ति खलु यदा हरिभजनं नाम तस्य किमस्ति हरौ तुष्टिः भवतु इति इच्छया सः भजनं करोति इति तस्य आशयः तर्हि तस्मात् अस्मिन् वाक्ये हरि किं भवति कर्म भवति हरि कर्म भवति इति अस्ति एतद् सामान्यम् एतस्य विवरणमस्ति तर्हि किञ्चित् एतस्य समन्वयं कृत्वा वयं पुनः टेक्स्ट वैयाकरणसिद्धान्तकौमुदीं प्रति वयं गच्छामः तत्र एवमस्ति
पश्यतु अत्र किञ्चित् समन्वयार्थं प्रयत्नः भवन्तः अवगन्तुं प्रयत्नं कुर्वन्तु। सर्वेषां धातूनाम् अर्थः तत्पूर्वमेव मया तदेव ह्यस्तनवर्गस्य गतवर्गस्य अस्माकम् आरम्भः आसीत्। किमस्ति यथा यथा सर्वेषामपि धातूनाम् अर्थः अस्ति फलम् अनन्तरं क्रिया च। क्रिया इत्युक्ते व्यापारः। क्रिया इति वदतु अथवा व्यापारः इति वा भवतु, तद्वयं यदा चिन्ता न, तत्र समानार्थे तस्य प्रयोगः, क्रिया वा भवतु व्यापारः वा भवतु। तत्र एवमस्ति, तत्र पुनः अग्रे पश्यामः, तत्र धातवः अपि तत्र एवमस्ति, सकर्मकाः अपि धातवः सन्ति, अकर्मकाः अपि धातवः सन्ति, तद्भवन्तः जानन्ति। सकर्मकाः धातवः अपि सन्ति, अकर्मकाः धातवः अपि तत्र सन्ति। सकर्मकधातुः यथा प्रयुज्यते, किं भवति तत्र प्रयुज्यते तदा फलम् एकत्र भवति, क्रिया अन्यत्र भवति इति भेदः। अर्थात् फलाश्रयः भिन्नः भवति, व्यापाराश्रयः भिन्नः भवति इति भेदः। सकर्मकक्रियाणाम् एवमस्ति, अर्थात् क्रियायाः अर्थद्वयं किं किमस्ति, व्यापारः अथवा क्रिया अनन्तरं फलं। तर्हि तत्र सकर्मकक्रियासु किं भवति, तत्र अधिकरणं भिन्नं भिन्नं भवति। अधिकरणं भिन्नं भिन्नं भवति। किं भवति तत्र, फलम् एकत्र भवति, अनन्तरं किं वदामः, व्यापारः अन्यत्र भवति इति। यदा सकर्मकधातुः यदा प्रयुज्यते तदा फलम् एकत्र भवति, क्रिया अन्यत्र भवति। फलं यत्र भवति सः कर्म इति स्पष्टं। फलं यत्र भवति सः कर्म। पुनः अतः एव फलाश्रयः कर्म इति उच्यते। फलाश्रयः कर्म इति अग्रेपि व्याकरणग्रन्थेषु, भूषणसारादिग्रन्थेषु एतत् स्पष्टम् इतोपि। फलव्यापारयोर्धातुराश्रयेतु तिङस्मृतः, फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति भूषणसारः। कश्चन मां ह्यः एषः प्रश्नः पृष्टः, केनचित् पृष्टः एषः प्रश्नः। किमस्ति इति, भवता यदुच्यते तत्सर्वं कुत्र प्रतिपादितमस्ति इति। एते विषयाः सर्व व्याकरणग्रन्थेषु प्रतिपादिताः विषयाः। यथा भूषणसारः, परमलघुमञ्जुषा इत्यादि व्याकरणशास्त्रस्य वाक्यार्थविचारकविषयाः यत्र भवन्ति तादृशग्रन्थेषु एते सर्वे विषयाः प्रतिपादिताः सन्ति। तस्य शास्त्रीयं विवरणं तत्र अस्ति। तत्र पश्यतु, पुनः प्रकृतम् अनुसरामः। फलं यत्र भवति सः कर्म, अतः एव फलाश्रयः कर्म इत्युच्यते। क्रिया यत्र भवति सः कर्ता, क्रिया यत्र भवति सः कर्ता, अत एव क्रियाश्रयः कर्ता इत्युच्यते। क्रियाश्रयः कर्ता इति वयं वदामः। तर्हि क्रियाश्रयः अथवा व्यापाराश्रयः, भवन्तः तत् पर्यायशब्दाः। क्रियाश्रयः इति भवतु अथवा किं वदामः वयं, व्यापाराश्रयः इति वदामः, तत्र चिन्ता नास्ति। तस्मात् क्रियाश्रयः कर्ता इति उच्यते। इदानीं तत्र एकम् उदाहरणेन वयं तद् पूर्वोक्त उदाहरणेन वयं तद् स्पष्टं कुर्मः। पश्यतु, अत्र सूदः तण्डुलं पचति। पूर्वम् एतद् उदाहरणम् अस्माभिः स्वीकृतमासीत्। सूदः तण्डुलं पचति इति उदाहरणं। तत्र किमस्ति, पच् धातु, पच् धातोः अर्थः किं भवति, पच् धातोः अर्थः विक्लित्तिरूपं फलं, क्रिया तदनुकूलक्रिया इति विषय भागद्वयम्। अर्थात् विक्लित्ति इति फलं, विक्लित्यनुकूलव्यापारः इति क्रिया इति द्वयं भवति। तर्हि तत्र पश्यतु, वयं किञ्चित् पश्यामः चेत् विक्लित्ति कुत्र भवति, विक्लित्ति तण्डुले भवति। विक्लित्ति तु सूदे न भवति, विक्लित्ति तु तण्डुले भवति, रैट्। अनन्तरं विक्लित्तिरूपं तत्र तण्डुलः, तस्मात् किं वदामः, विक्लित्तिः तण्डुले भवति। तण्डुले भवति इति कृत्वा तण्डुलः कर्म, तण्डुलः कर्म। पुनः
क्रिया कुत्र भवति? क्रिया तु सूदे भवति। क्रिया कर्ता सः करोति, व्यापाराश्रयः अत्र सूदः। सूदः क्रियां निर्वर्तयति, तेन कारणेन क्रिया सूदे, अतः सूदः कर्ता इति अस्ति। इदानीं पश्यतु, अत्र फलाश्रयः फलम् एकत्र भवति, क्रिया अन्यत्र भवति। तस्मात् एषः प्रयोगः, एषः धातुः किं भवति? सकर्मकधातुः इति उच्यते। सकर्मकप्रयोगः भवति, सकर्मकधातुः एषः। किमर्थं? तत्र फलाश्रयः भिन्नमस्ति, व्यापाराश्रयः भिन्नमस्ति। इदानीं वयम् अवगन्तुं शक्नुमः। यदि व्यापाराश्रयः अनन्तरं फलाश्रयः च एकः एकत्रैव भवति, उभयमपि एकत्र भवति, फलं व्यापारः च एकत्र भवति, तादृशः प्रयोगः, तादृशः धातुः अकर्मकधातुः इत्युच्यते। अकर्मकधातुः इत्युच्यते। पश्यतु, तत्र एवमस्ति, अकर्मकधातुः यदा प्रयुज्यते, अकर्मकधातुः यदा प्रयुज्यते तदा किं भवति? अकर्मकधातोः प्रयोगे तदा फलं क्रिया च कर्तरी एव भवतः। एकत्र भवति इत्युक्ते कर्तरी एव भवतः, अन्यत्र इति केवलं कर्मणि न भवति, कर्तरी एव भवति। कारणं कर्तारं विना क्रिया तु न भवति, तस्मात् कर्तरी एव भवति। पश्यतु, अकर्मकधातुः यदा प्रयुज्यते तत्र किं भवति? फलम् अनन्तरं क्रिया च कर्तरी एव तत्र भवतः इति उक्तम्। यथा चन्द्रः वर्धते इति उदाहरणम्। अत्र पश्यतु, वर्धते इति अस्ति। वर्धते इति प्रयोगः वृद्धधातु, वृद्धधातोः प्रयोगः कृतः, वर्धते इति। अत्र पश्यतु, वृद्धिरूपं फलम् अस्ति, तदनुकूलक्रिया च अस्ति। विषयद्वयं किं किम् अस्ति? फलमस्ति, व्यापारः अस्ति। वृद्धिरूपं फलं, तदनुकूलः व्यापारः, द्वयम् अभवत्। तर्हि तत् कुत्र भवति इदानीम्? एतद् उभयमपि कुत्र भवति? कर्तरि चन्द्रे एव भवति। वृद्धि तस्य कर्ता चन्द्रः। वृद्धि कुत्र भवति? चन्द्रौ एव भवति, चन्द्रे एव भवति। तस्मात् फलाश्रयः अपि चन्द्रः। तर्हि चन्द्रः एव अत्र व्यापाराश्रयः, चन्द्रः एव अत्र फलाश्रयः च। तस्मात् फलम् अनन्तरं व्यापारः च कर्तरि एव भवतः, कर्तरि एव भवतः। तस्मात् अयं प्रयोगः कीदृशः प्रयोगः भवति? अकर्मकप्रयोगः इत्युच्यते। अकर्मकप्रयोगः इति अस्ति। तर्हि एतावत् अस्माभिः इदानीं सकर्मकप्रयोगः कः, अकर्मकप्रयोगः कः इति वयं ज्ञातवन्तः। तस्मादेव बहवः धातवः, तत्र तालिका इति सकर्मकधातूनाम् एकः गणः, अकर्मकधातूनां किञ्चिदस्ति, परन्तु कुत्रचित् केचन धातवः प्रयोगानुसारं तत्र किं भवितुम् अर्हति? प्रयोगानुसारं कुत्रचित् सकर्मकत्वम् अकर्मकत्वं च तत्र भवितुम् अर्हति। यदा उदाहरणाय अहं पश्यामि, यदा नदी वहति, नदी वहति इति अस्ति, वह धातुः अस्ति। अत्र वहनरूपं फलमपि अस्ति, तदनुकूलक्रिया च अस्ति, तदनुकूलव्यापारः च अस्ति। तर्हि अयं प्रयोगः उभयस्यापि आश्रयः नदी अस्ति, उभयस्यापि आश्रयः नदी वहति, तर्हि अकर्मकत्वम् अस्ति। अर्थात् तत्र फलाश्रयोपि नदी अस्ति, व्यापाराश्रयोपि नदी अस्ति, तर्हि तत्र अकर्मकत्वं भवति। पश्यतु, यदा वृषभः भारं वहति इति प्रयोगः, वृषभः भारं वहति इति प्रयोगे तत्र किं भवितुम् अर्हति? तत्र तु एवमस्ति, सकर्मकत्वं भवति। तत्र सकर्मकः भवति। किमर्थम् इत्युक्ते तत्र भारं वहति इत्यस्य किं भवति? फलाश्रयः भारमस्ति, अनन्तरं व्यापाराश्रयः तत्र वृषभः भवति। तस्मात् तत्र तु भेदः अस्ति। तर्हि एवं कुत्रचित् एतादृश सत्प्रयोगाः अपि भवन्ति, एतदपि अस्माभिः अवगन्तव्यमस्ति। इदानीम् एतस्मिन् विषये अहं पश्यामि, एतावत् पर्याप्तं भवति इति मन्ये। सामान्यतः इदानीम् ईप्सिततमम् इत्यस्य कः अर्थः इति
सामान्यरूपेण वयम् इदानीम् अत्र अवगतवन्तः। तस्य प्रयोगः अपि कथं भवति इति। अनन्तरं तत्र द्वितीया विभक्ति भवति, तस्मिन् विषये तु अस्माभिः अग्रे चर्चा करणीया अस्ति। इदानीं सद्य कर्तुरीप्सिततमं कर्म इत्यस्य विवरणम् इदानीम् अत्र सामान्यतया मया कृतमस्ति। तर्हि वयं किञ्चित् तत्र इतोपि वयम् अग्रे अस्माभिः गन्तव्यमस्ति। पश्यामः कर्तुरीप्सिततमं कर्म। इदानीं सूत्रार्थं पश्यामः। कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं स्यात् इति वयं विवरणं कृतवन्तः ह्यः। तत्रापि अहम् एकैकशब्दस्य विवरणम् इदानीं कर्ता कः इति उक्तं। व्यापाराश्रयः अथवा क्रियाश्रयः कर्ता। कर्तुः क्रियया कर्ता यत् क्रियां करोति क्रियया आप्तुं तदपि अहम् उक्तवान्। तत्र ईप्सिततमम् इति शब्दस्य प्रयोगः अस्ति। मूलतः सः धातुः आप्ल धातुः। आप्ल धातु व्याप्तौ इत्यर्थे आप्ल धातोः प्रयोगः भवति। तस्मात् सन्नन्तात् मतिबुद्धि पूजार्थेभ्यश्च इति वर्तमानार्थे तत्र तप् प्रत्ययः भवति। तर्हि ईप्सित इति रूपं भवति। ईप्सित इति रूपात् तरप् तमपौ खः इति भवन्तः घ प्रत्यय घ इति यदा तरप् प्रत्ययः तमप् प्रत्ययः इति प्रत्ययद्वयं तत्र किं भवति। तत्र अतिशयेन ईप्सितम् इत्यर्थे अतिशयेन अत्यन्तम् ईप्सितम् अतिशयेन ईप्सितम् इत्यर्थे तत्र ईप्सिततमम् इति प्रयोगः भवति। ईप्सिततमम् इति तदर्थं तस्यैव विवरणं दत्तम्। आप्तुम् इष्टतमम् इति। ईप्सिततमम् इत्यस्य अर्थः एषः। आप्तुम् इष्टतमं कारकं कारकम् इति विवरणं जातं। तस्य पदस्यापि वयं पूर्णविवरणं कृतवन्तः। कर्मसंज्ञं स्यात् इति उक्तं। तर्हि सूत्रार्थः इदानीं स्पष्टः। कर्तुः क्रियया आप्तुम् इष्टतमं सम्बद्धं भवितुं सम्बद्धः भवतु इति इष्यमाणं तदस्ति कारकं कर्मसंज्ञं स्यात् इति। तत् वयं पूर्वम् इदानीं गतदिवसस्य अद्यतनवर्गे च तस्य विषयः इदानीम् अवगतः इति मन्ये। तत्र अग्रे गच्छामः वयं। तत्र केचन शब्दाः सन्ति खलु एतस्मिन् सूत्रे। कर्तुः इति किमर्थम्, ईप्सिततमम् इति किमर्थं, कर्म इति किमर्थम् इति त्रयाणामपि शब्दानां प्रयोजनं प्रतिपादयति सूत्रे। तत्र किञ्चित् आशङ्का, तस्य समाधानमपि अत्र भवति। तस्मादेव आरभ्यते। तत्र कर्तुः किम् इति प्रश्नः भवति। तर्हि एतस्य दलप्रयोजनम् इति वा भवतु पदप्रयोजनम् इति वा भवतु, यदा दलप्रयोजनं यदा दर्शयति तदनन्तरं किञ्चित् एक प्रत्युदाहरणमपि दर्शयति। अर्थात् अस्मिन् सूत्रे अस्य पदस्य प्रयोगेण कः लाभः इति प्रश्नः। तदेव कर्तुः किम् इति प्रश्नः। इत्युक्ते अस्मिन् सूत्रे कर्तुः इति पदस्य प्रयोजनं किम् एतद् अग्रेपि दृश्येत। सर्वेषु सूत्रेषु सामान्यतः बहुषु सूत्रेषु वैयाकरणसिद्धान्तकौमुद्यां तत्र दलप्रयोजनमपि प्रतिपादयति। दलप्रयोजनं तत्र प्रतिपादयति। तर्हि तत्र एतेन सूत्रेण तत्र किं प्रयोजनम्, एतेन शब्देन अत्र किं प्रयोजनम् इति तस्य प्रश्नः। तस्य उत्तरमपि तत्र प्रत्युदाहरणमपि दर्शयति, अनन्तरं तस्य विवरणमपि करोति। तद् वयम् अग्रे इदानीम् एकैकं वयं पश्यामः। तत्र प्रथमं कर्तुः किम् इति अस्ति। प्रश्नः एषः अस्ति, कर्तुः इति अस्य आवश्यकता अस्ति वा इति तत्र प्रश्नः। किमर्थम् अयं प्रश्नः भवति इत्युक्ते तस्य आशयः एवमस्ति। तत्र तत्र एतत् किञ्चित् मनोरमां पश्यामः, अहं दर्शयामि। अत्र वयम् अत्र पश्यामः। तण्डुला एतत् सर्वम् अस्माभिः ह्यः दृष्टमस्ति। एतत् किं यथा तण्डुलान् पचति इत्यत्र विक्लित्त्यनुकूलः व्यापारः पचेरर्थः एतावत्पर्यन्तम् अहं ह्यः दर्शितवान् भवतां पुरतः। तदेव अहम् उक्तवान् विक्लित्त्यनुकूलः व्यापारः नाम किं भवति इति प्रतिपादितवान्।
तस्य किञ्चित् इतोपि तत्र विवरणं दत्तं। तप्तोदक प्रस्वेदनकृत प्रशिथिलावयवकत्वात्मक मृदुविषतत्वं विक्लिप्तिः तदनुकूलः व्यापारः। तत् पूर्ण पचति इत्यस्य विवरणमस्ति एतत् इति कारके इत्यादि सूत्रे भाष्ये स्पष्टम् इति। अर्थात् पचति इत्यस्य केवलं भवन्तः भीताः न भवन्तु। केवलं पचति इत्यस्य तत्र किञ्चित् शाब्दबोधः अत्र विव्रियते। कथं? तत्र किमस्ति? तप्त उदक प्रस्वेदनकृत प्रशिथिलावयवकत्व आत्मक मृदुविषतत्वं विक्लिप्ति। विक्लिप्ति इत्यस्य अर्थः एषः। विक्लिप्ति इति शब्दस्य अर्थः एषः। किमस्ति? तप्त उदक प्रस्वेदनं। तप्त उदके तण्डुलं स्थापयति, प्रस्वेदनं करोति, तेन शिथिलं भवति तस्य अवयवः, तर्हि तादृशं मृदु भवति, तद् विक्लिप्ति इत्युच्यते। तप्तोदक प्रस्वेदनकृत प्रशिथिलावयवकत्वात्मक मृदुविषतत्वं विक्लिप्तिः तदनुकूल व्यापारः। अर्थात् तद् मृदुविषतत्वं भवितुं कीदृशः व्यापारः आवश्यकः? अधिश्रयण उदकासेचन एथोपकर्षण प्रज्वलनादिरूप इति कारके। तत्र पाकक्रिया, पुरातनकालस्य पाकक्रिया अस्ति, इदानीन्तनकाले एतत् न भवति। पुरातनकाले चुल्लिकायां पाकं करोति, तर्हि एकं पात्रं स्वीकृत्य तस्य उपरि भवति, जलं पूरयति, आसेचनं कृत्वा तदनन्तरम् अधः प्रज्वलनादिकं करोति इत्यादिकं। तद् इन्धन एथो उपकर्षणम्। एथो उपकर्षणम् इति चुल्लिकायाः अधः काष्ठादिकं स्थापयति। एथः इति इन्धनं, तत् स्थापयति, तदनन्तरं प्रज्वलनादिरूपं यः कोऽपि व्यापारः। इदानीन्तनकाले चेत् ग्यास् स्टव् मध्ये उपरि स्थापयति, तद् लैटर् उपयुज्य तद् ज्वालयति। इदानीन्तनकाले व्यापारः इति सः व्यापारः। तत्र कुक्कर् इत्यादिकम् आगच्छति इदानीन्तनकाले। पुरातनकाले तत् किमपि नासीत् इति। अतिश्रयण उदकासेचन एथोपकर्षण प्रज्वलनादिरूप इति कारके। एतत् सर्वं कल्पना नास्ति, भाष्ये उक्तमस्ति एतस्य एव। अस्तु, नाम तत् केवलम् अत्र प्रश्नः। इतः वयम् अग्रे गच्छामः किञ्चित्। अत्र सूत्रे कर्तृपदस्य आवश्यकता अस्ति वा? कर्तुः इति पदस्य आवश्यकता अस्ति वा? किमर्थम् इत्युक्ते व्यापारार्थं कर्तृशब्दस्य आवश्यकता अस्ति इति तु तत्र वक्तव्यम् इति। विशेषतया कर्तुः इति वक्तव्यं नास्ति इति वदति। किमर्थं? यदि क्रिया भवति चेत् कर्ता स्वयमेव भवति। कर्तुः ईप्सिततमं कर्म इत्यत्र कर्तुः ईप्सिततमेवमेव भवति खलु। कर्ता इति विशेषतया वक्तव्यं भवति वा? यः क्रियां निर्वर्तयति, कारकाधिकारः अस्ति, कारकस्य अधिकारः अस्ति खलु। यः क्रियां निर्वर्तयति तद्विना तु कारकम् अथवा क्रिया तु न भवति। कर्तारं विना क्रिया भवति वा? कर्तारं विना क्रिया न भवति। कर्तारं विना तस्मात् कर्तुः ईप्सिततमम् इति कर्तुः इति कारणस्य वस्तुतः आवश्यकता न दृश्यते इति एका आशंका। पश्यतु, व्यापारलाभाय तत्, अर्थात् व्यापारप्राप्तिनिमित्तं व्यापारः भवतु, व्यापाराय क्रियायै एतदिति न च वाच्यं, तथा न चिन्तनीयं। किमर्थं? यदा तत्र कर्तुः ईप्सिततमम् इति वयं प्रयोगं कुर्मः। ईप्सिततमं कर्म, कर्तुः इति शब्दं किञ्चित् पार्श्वे स्थापयामः। केवलं किं चिन्तयामः? ईप्सिततमं कर्म। पदत्रयं मास्तु, पदद्वयं भवतु। किम्? ईप्सिततमं कर्म इत्येव भवतु, कर्तुः इति मास्तु। तर्हि एका जिज्ञासा भवति। का जिज्ञासा भवति? ईप्सिततमम् अस्ति खलु, केन ईप्सिततमं? केन आप्तुम्? ईप्सिततमम् इत्यस्य किमस्ति? आप्तुं, कर्तुः क्रियया आप्तुं किमस्ति? सूत्रार्थं पश्यतु भवन्तः। कर्तुः क्रियया आप्तुम् इष्टतमम् इति अस्ति। आप्तुम् इष्टतमम् इति अस्ति। तर्हि स्वाभाविकं तत्र एक जिज्ञासा भवति, केन आप्तुम् इति। रैट्? आप्तुम् इति अस्ति खलु, तर्हि केन आप्तुम् इति भवति। इत्याकाङ्क्षायाम् अयं कारकाधिकारः अस्ति। कारकाधिकारादेव कर्तुः इति, कर्तुः क्रियया आप्तुम् इति। कर्तुः इति तु स्वयमेव तत्र अध्याहारः भवति, स्वयमेव तत्र एतद्भवति इति तल्लाभात् इति। कारकाधिकारादेव तल्लाभात्, अर्थात् क्रिया कर्तारं विना तु न भवति। कारकाधिकारः तत्र अस्ति,
कर्तारं विना क्रियां निर्वर्तयति कर्ता, क्रियायाः निर्वर्तकः अस्ति कर्ता अस्ति, तदेव स्वातन्त्र्यं प्राधान्यम् इत्यादि शब्दैः वयं तत्र व्यवहारं, कर्तारं विना क्रिया तु न भवति। तर्हि कर्तुः इति अण्डर्स्टुड् अस्ति तत्र। कर्तुः क्रियया आप्तुं, कर्तुः क्रियया आप्तुम् इति कर्तुः इति पदम् अण्डर्स्टुड् अस्ति। मात्रालाभं पुत्रोत्सवं मन्यन्ते वैयाकरणाः। वैयाकरणानां स्वभावः कथमस्ति? एकमात्रालाभः भवति चेदपि यदा पुत्रः जातः इव आनन्दः भवति। तर्हि एकपदस्य लाभः भवति चेत् एक डजन् पुत्राः भवन्ति इति लाभः भवति, आनन्दः भवति। तर्हि तत्र कर्तुः इति पदं मास्तु इति आशंका अस्ति। तत् स्वयमेव तत्र कर्तुः इति पदस्य प्रयोगेण विना कारकाधिकारादेव तत्र कर्ता कर्तृर्थं तत्र प्राप्नोति इति आशंकां दर्शयति। तर्हि तस्य उत्तरं वदति तथा नास्ति, तस्य पदस्य प्रयोजनम् अस्ति। कर्तुः ईप्सिततममेव कर्म भवेत् इति अस्ति। तर्हि अन्यस्य ईप्सितमपि वाक्ये भवति वा? भवति, कुत्रचित् भवति। तादृशसन्दर्भे तद् मा भवतु इति कृत्वा यदा कर्तुः ईप्सिततमं भवति तदा कस्मिंश्चित् वाक्ये कर्मणः ईप्सिततमोपि भवितुमर्हति, तद् कर्मसंज्ञां न प्राप्नोति। तस्य उदाहरणं पश्यामः। माषेषु प्रत्युदाहरणम् अस्ति एतत्। माषेषु अश्वं बध्नाति इति एकं प्रत्युदाहरणं। किमस्ति तत्र प्रत्युदाहरणं? माषेषु अश्वं बध्नाति इति अस्ति। कुत्रचित् माषः, माषः नाम उडद् इति वदति, तस्य क्षेत्रमस्ति। कस्यचित् एक अश्वः तद् घातितुम् इच्छति, तद् गच्छति। तर्हि उडद् इति माषखादनेन अश्वस्य उदरपीडादिकं भवितुम् अर्हति। तेन कारणेन तद् मा खादतु इति कृत्वा अश्वपालकः तम् अश्वं बध्नाति इति माषेषु अश्वं बध्नाति इति वाक्यस्य आशयः। अर्थात् माषेषु भक्षणाय प्रवृत्त्युन्मुखम् उदरव्यथाभयात् तद्भक्षणात् निर्वर्तयितुम् अन्यत्र बध्नाति इति वाक्यस्य अर्थः। एतद् मनोरमायाम् एतद् वाक्यस्य अर्थं स्पष्टं दत्तमस्ति, भवन्तः पठितुं शक्नुवन्ति। अत्र पश्यतु, माषेषु भक्षणाय प्रवृत्त्युन्मुखम् उदरव्यथाभयात् तद्भक्षणात् निर्वर्तयितुम् अन्यत्र बध्नाति इति अर्थः। अत्र अस्मिन् वाक्ये तत्र किमस्ति? अत्र माषाणां कर्मत्वनिवृत्त्यर्थं कर्तृग्रहणम्। अस्मिन् वाक्ये माषाणां कर्मत्वं मा भवतु, अश्वः एव कर्म भवतु। अस्मिन् वाक्ये पश्यतु, माषः माषेषु इति अधिकरणम्, अश्वः अत्र किमस्ति? अश्वः कर्म, बध्नाति इति क्रिया। कर्ता तु अध्याहार्यः, एकः चैत्रः मैत्रः वा कोऽपि वा भवतु। चैत्रः माषेषु अश्वं बध्नाति वा अथवा मैत्रः माषेषु अश्वं बध्नाति वा इति कर्ता एक्स्, भवन्तः तत् कमपि नाम तत्र स्थापयितुं शक्नोति। अत्र पश्यतु, अत्र माषाणां कर्मत्वनिवृत्त्यर्थं कर्तृग्रहणम् इति भावः। तर्हि तत्र समस्या भवति, समन्वयः करणीयः। कर्तृग्रहणे कृते अर्थात् कर्तुरीप्सिततमं कर्म इति सूत्रे कर्तृग्रहणे कृते, कर्तृशब्दस्य प्रयोगे कृते कथं न उक्तदोषः, अर्थात् पूर्वोक्तदोषः कथं न भवति इति कर्तृशब्दस्य कथं तत्र समन्वयः करणीयः एतेन वाक्येन इति चेत् तत्र उक्तम्। अत्र द्वयोः ईप्सा अस्ति, ईप्सा द्वयमस्ति। अत्र अश्वः माषं खादितुम् इच्छति, अश्वः माषं खादितुम् इच्छति, रैट्? तं निवारयति अश्वपालकः, मैत्रः वा चैत्रः। तर्हि कर्म अस्ति अश्वः, अश्वस्य ईप्सा कुत्र अस्ति? अश्वस्य ईप्सिततमं किमस्ति? माषः, तद् घातितुम् इच्छति। परन्तु अपरकर्तुः अर्थात् चैत्रस्य ईप्सा किमस्ति? चैत्रस्य ईप्सा अस्ति अश्वं निवारयतु ततः इति।
अर्थात बन्धनक्रिया तत्र इच्छा अस्ति बन्धनक्रियया केन सह सम्बद्धुम् इच्छति अश्वेन सह सम्बद्धुम् इच्छति तर्हि अश्वः क्षम्यतां कृपया भवन्तः सिमरन् तत्तु आल् म्यूट् आल् अत्र एवमस्ति पश्यतु बन्धनं कर्मीभूतस्य अश्वस्यैव अत्र माषाः ईप्सिताः न तु बन्धनकर्तुः बन्धनकर्ता माषं न इच्छति माषस्य इच्छा कस्य अस्ति माषे रुचिः कस्य अस्ति अश्वस्य अस्ति तर्हि अश्वस्य ईप्सिततममस्ति माषः अश्वः अस्मिन् वाक्ये कर्म तर्हि कर्मणः ईप्सितमस्ति माषः कर्तुः ईप्सितमस्ति अश्वबन्धनम् तर्हि ईप्सितद्वयम् अभवत् खलु माषः किं माषं खादितुम् अश्वः इच्छति तर्हि माषः इति कर्मणः ईप्सिततमम् कर्म इति अश्वः चैत्रः इति कर्ता तस्य ईप्सिततमं किमस्ति अश्वस्य बन्धनं तत्र बन्धनेन सह केन सह सम्बद्धुमिच्छति अश्वेन सह सम्बद्धुम् इच्छति पूर्वं चिन्तयतु यदा बालः ग्रामं गच्छति संयोगरूपे बलेन कुत्र सम्बद्धुम् इच्छति ग्रामे सम्बद्धुम् इच्छति तस्मात् ग्रामः कर्म तत्र मम पूर्वप्रतिपादितवाक्यानां किञ्चित् स्मरणं करोतु अत्र बन्धनक्रिया कृते एकत्र स्थापनम् इति तस्य फलं तदनुकूलव्यापारः तर्हि तेन व्यापारेण केन सह सम्बद्धुं चैत्रः इच्छति अश्वेन सह तर्हि कर्तुः ईप्सिततमं किमस्ति अश्वः कर्मणः ईप्सिततमम् अस्ति किं माषः रैट् वाक्यम् एकमस्ति इदानीं केवलं वयम् ईप्सिततमं कर्म इति वदामः चेत् किं भवितुमर्हति कर्तुः ईप्सिततममपि कर्म भवति कर्मणः ईप्सिततममपि कर्म भवति रैट् यदि ईप्सिततमं कर्म इति भवति चेत् तत्र किं भवति तत्र नियमः नास्ति खलु तत्र किमस्ति कर्तुः एव ईप्सिततमं कर्म इति वक्तुं न शक्नुमः कारणं सूत्रं केवलम् ईप्सिततमं कर्म इति भवति सूत्रं केवलम् ईप्सिततमं कर्म इति भवति ईप्सिततम इत्येव भवति सूत्रम् इति चिन्तयतु ईप्सिततमं तत्र कर्म इति भवति चेत् तत्र दोषः भवति पश्यतु अत्र ईप्सितमं कर्म इति भवति चेत् अस्माकं संशयः अस्ति अर्थात् कर्तुः ईप्सितं वा कर्मणः ईप्सितं वा एतादृशवाक्येषु अत्र वाक्ये किं भवति माषः अस्ति माषः इति क्षम्यताम् माषः इत्यपि माषः अपि तत्र किं भवितुमर्हति माषः अपि कर्म भवितुमर्हति कस्य दृष्ट्या माषः कर्म भवितुमर्हति अश्वस्य दृष्ट्या रैट् अश्वस्य दृष्ट्या माषः कर्म भवितुमर्हति किमर्थं तत्र माषस्य अश्वस्य ईप्सिततममस्ति माषः द्वितीयं किमस्ति अश्वः ईप्सिततममस्ति अश्वः कर्म भवितुमस्ति तत्र कस्य कर्तुः इत्युक्ते भवन्तः अत्र एकं वाक्यम् एकशब्दं वयं स्थापयामः चैत्रः इति चैत्रस्य कर्तुः इति तर्हि पश्यतु अत्र एतस्मिन् वाक्ये कर्तुः ईप्सितमपि कर्म भवितुमर्हति कर्मणः ईप्सितमपि कर्म भवितुमर्हति तर्हि तत्र कष्टं भवति तत्र वाक्ये समन्वयः न भवति इति कृत्वा तत्र किमस्ति कर्तुः इति पदस्य प्रयोगं कृतवान् आचार्यः तेन नियमः कृतः कः नियमः कृतः कर्तुः ईप्सिततममेव किं भवति कर्तुः ईप्सिततममेव क्रिया भवति कर्मणः ईप्सितं तु क्रिया न भवति कर्मणः ईप्सितं तु क्रिया न भवति कर्तुः ईप्सिततममेव कर्म भवति इति तद्दर्शयितुं तत्र इदानीं वयं मूलग्रन्थं पश्यामः पश्यतु अत्र कर्मणः ईप्सिताः माषाः न तु कर्तुः
तत्र बन्धनकर्मीभूतस्य अश्वस्य एव अत्र माशाः ईप्सिताः न तु बन्धनकर्तुः। कारण तस्य उद्देशः कः अस्ति? अश्वरक्षणस्यैव तदपेक्षितत्वात् इत्यर्थः। तस्य कर्तुः चिन्तनं, कर्तुः इच्छा किमस्ति? अश्वरक्षणमेव तस्य इच्छा अस्ति। अश्वस्य व्यथा न भवेत्, अश्वस्य रोगपीडा न भवेत् इति तस्य इच्छा अस्ति। तर्हि तस्मात् माशस्य अधिकरणत्वम् अभवत्। अन्यथा अस्मिन् वाक्ये माशशब्दः अपि तत्र कर्म भवितुम् अर्हति स्म। तद् मा भवतु। तादृश एतत् प्रत्युदाहरणम्, एकम् उदाहरणमस्ति। एतादृश अन्यवाक्यानि अपि भवितुम् अर्हन्ति। तादृशसन्दर्भेषु किं न भवेत्? कर्तुः एव तत्र ईप्सिततमं कर्म भवेत्। कर्मणः ईप्सितं वा तत्र कर्म न भवेत् इति दर्शयितुम् आचार्यः सूत्रे कर्तुः इति पदस्य प्रयोगं कृतवान् इति तस्य पदस्य प्रयोजनमस्ति इति एकः विषयः। इदं ज्ञातं स्यात् इति अहं चिन्तयामि। सूत्रे पश्यतु, इदानीं टेक्स्ट् पश्यामः। कर्तुः किं? तत्र माशेषु अश्वं बध्नाति। कर्मणः ईप्सिताः माशाः न तु कर्तुः इति तत्र अस्ति। कर्मणः ईप्सिताः माशाः न तु कर्तुः। तस्मात् तत्र किमस्ति? कर्तुः इत्यस्य प्रयोगेण केवलं कर्तुः ईप्सिततमस्य अश्वस्यैव तत्र कर्मसंज्ञा भवति। कर्मणः ईप्सितस्य माशस्य तत्र कर्मसंज्ञा न भवति इति तस्य प्रयोजनम् उक्तम्। तदनन्तरम् इदानीम् एतत् ज्ञातम् इति स्यात्। अग्रे वयं गच्छामः। तत्र सूत्रे तमप् ग्रहणं किम् इति अस्ति। तमप् ग्रहणं किमर्थम् इति तत्र एकः प्रश्नः। तमप् ग्रहणम् इत्युक्ते ईप्सिततम इति किमर्थम् इति प्रश्नः। ईप्सिततम इत्युक्ते तत्र अहम् उक्तवान् आप्लुधातौ व्याप्तौ इत्यर्थे आप्लुधातुः अस्ति। आप्लुधातोः तत्र प्रयोगः अस्ति। तस्य व्याप्तौ इति सन्नन्तरूपमस्ति। सन्नन्तात् पुनः तत्र तप्रत्ययान्तः शब्दः एषः। तत्र किं भवति? ईप्सित इति शब्दः भवति। ईप्सित इति शब्दात् पुनः तत्र तमप् ग्रहणं कृतमस्ति। तमप् ग्रहणं कृत्वा तत्र ईप्सिततम इति प्रयोगः अस्ति। अतिशयेन ईप्सितम् इत्यर्थे ईप्सिततम इति प्रयोगः अस्ति। ईप्सिततमम् इति किमर्थम्? ईप्सितं पर्याप्तं खलु इति प्रश्नः। ईप्सितम् इत्युक्ते इष्टम् इति, इष्यमाणम् इत्यर्थः। इष्टतमम् इति किमर्थं? तदेव ईप्सिततमम् इति किमर्थं? तमप् ग्रहणम् अत्यन्तम् इति अतिशयत्वं किमर्थं तत्र दर्शयति इति विषयः। तस्यापि तत्र विवरणं कृतमस्ति। अर्थात् तमपन्तम् ईप्सिततमम् इत्येतत् किमर्थम् इति मनोरमां पश्यामः। पश्यतु, अत्र तमप् ग्रहणं किम् इति अस्ति। तमपन्तम् ईप्सिततमम् इत्येतत् किमर्थं? कर्तुर्देशं कर्म इत्येव अस्तु प्रश्नः इति प्रश्नः। किमर्थं वयं कर्तुः ईप्सिततमं कर्म इति वदामः? तत्र एवमस्ति, कर्तुः उद्देशं कर्म इति पर्याप्तं भवति खलु, अथवा कर्तुः ईप्सितं कर्म इति पर्याप्तं खलु। ईप्सिततम इति ग्रहणेन कः लाभः इति प्रश्नः। तर्हि तत्र एकम् उदाहरणं दत्तमस्ति। तत्र पयसा ओदनं भुङ्क्ते, पयसा ओदनं भुङ्क्ते इति तत्र एवम् एकं प्रयोगः। एकः ओदनं खादति। तर्हि किं योजयित्वा खादति? पयः योजयित्वा खादति। पयः योजयित्वा सः भुङ्क्ते। सूत्रे कर्म इत्युक्ते क्रिया नास्ति, क्रिया क्रिया भवति। कर्म इत्युक्ते ईप्सिततमम् इति कश्चन प्रश्नः आगतः। कर्म इति
सामान्यलौकिकव्यवहारेषु भवतः कर्म कर्म इति क्रिया इति अस्ति। व्याकरणशास्त्रे कर्म इत्युक्ते टेक्निकली पारिभाषिकः अर्थः कर्तुरीप्सिततमं कर्म इति। कर्मणः कर्मशब्दस्य क्रिया इति अर्थः अत्र नास्ति। अस्तु, तमपन्तम् ईप्सितम् इत्येतत् किमर्थं? कर्तुरुद्देशं कर्म इत्येव प्रश्नः। तर्हि अहम् उक्तवान् पयसा ओदनं भुङ्क्ते इति प्रत्युदाहरणं तत्र दर्शितमस्ति। पयसा ओदनं भुङ्क्ते, पयसा ओदनं भुङ्क्ते इत्यत्र किं भवति? पयसा ओदनं भुङ्क्ते इत्यत्र पयसा मिश्रम् इत्यर्थः। पयसा मिश्रं, यदा दुग्धं स्थापयित्वा कोऽपि ओदनं खादति इति अस्ति। अत्र खादने विषयद्वयमस्ति। ओदनमपि खादति, पयसः अपि सेवनं भवति। तत्र खादनं तु उभयमपि भवति, कारण ओदनेन सह पयः अपि अस्ति। तर्हि भोजने उभयमपि भवति। तर्हि तत्र कुत्र तस्य ईप्सिततमत्वम् इत्यत्र भोक्तुः ओदने, यद्यपि अत्र भोक्तुः ओदन एव पयसा मिश्रः उद्देशः, न तु केवलं पयः नापि केवलम् ओदनः इति अस्ति। तत्र एवमस्ति, तत्र विषयः अस्ति, सः केवलम् ओदनेनापि प्रसन्नः न भवति, केवलं पयसा अपि प्रसन्नः न भवति। पयः ओदनेन मिश्रीकृत्य सः खादति इति तस्य वाक्यस्य आशयः। अयं केवलं पयःपानेन न तुष्यति, केवलं नापि केवल ओदनेन, केवलं पयसः पानेन अपि सः तस्य एतत् न भवति। तदनन्तरं केवलम् ओदनेनापि सः किं न भवति, सः प्रसन्नः न भवति। कदाचित् एवं भवति। एवं तस्य प्रत्युदाहरणस्य आशयः एषः, यदा भुक्तवान् एव कुत्रचित् सः भोजनं कृतवान् स्यात्, तदनन्तरं पयोलिप्सया पुनः ओदनभोजने प्रवर्तते, तदेदं प्रत्युदाहरणम् इति अस्ति। तत्र किमस्ति? तत्र पयः तत्र मिश्रणसाधनम् अस्ति। पयः तत्र ओदने मिश्रयति, मिश्रणसाधनं भवति। यद्यपि पय एव उद्देशं भुजिक्रियां प्रति, तथापि भुजिक्रिया कर्मीभूतम् ओदनं प्रति मिश्रणसाधनतया गुणत्वेनैव तस्य उद्देशः भवति, न तु भोज्यत्वेन। अर्थात् मुख्यभोजनम् इत्यर्थः तत्र न भवति। तत्र कस्मिन् किञ्चित् मिश्रणं, यद् मिश्रणं करोति तस्य गुणत्वमस्ति, सः गुणः भवति, सः तु तत्र मुख्यं न भवति। तत्र भुजिक्रियायाम् ओदनमस्ति, तत्र मिश्रणसाधनमस्ति पयः। मिश्रणसाधनतया, साधनमस्ति चेत् तत् किं भवति? साधनमस्ति चेत् तत् करणं भवति, तस्मात् तृतीया विभक्तिः भवति पयसा इति। साधनमस्ति चेत् तृतीया। तर्हि तत्र ईप्सिततमम् अस्ति तत्र ओदनं, तस्मिन् ओदने मिश्रीकरणाय ईप्सितमस्ति, तस्य पयः अपि ईप्सितमस्ति, पयः ईप्सितमस्ति, ओदनम् ईप्सिततममस्ति। पयः तेन कारणेन तत्र मिश्रणमस्ति, मिश्रणसाधनं भवति। तत्र मिश्रणसाधनं भवति इति कृत्वा तस्य करणत्वं भवति। पयः ईप्सितमस्ति, ईप्सिततमं नास्ति। तर्हि तस्मात् तत्र पयसः किं भवति? गुणत्वेन ओदनस्य किं भवति? तत्संस्कार्यतया उद्देशत्वात् ओदनस्यैव ईप्सिततमत्वं, न तु पयसः अपि इति। पश्यतु, पयसः गुणत्वेन ओदनस्य तत्संस्कार्यतया उद्देशत्वात् ओदनस्यैव ईप्सिततमत्वं, न तु पयसः इति तावदस्ति। तत्र एवमस्ति, पयः साधनरूपेण भवति अत्र, पयः साधनरूपेण भवति अत्र। किमर्थं? तत्र मुख्यं तु ओदनमस्ति। यदि सूत्रे तमप् ईप्सिततमम् इति प्रयोगः नास्ति, तर्हि किं भवति? ओदनमपि ईप्सितमस्ति, पयः अपि ईप्सितमस्ति, उभयोरपि कर्मसंज्ञा भवितुमर्हति स्म। अत्र उभयोः कर्मसंज्ञा न भवति, ईप्सिततमस्यैव कर्मसंज्ञा भवति।
केवलम् ईप्सितस्य न भवति। एतस्मिन् विषये स्पृहेरीप्सितः इति सूत्रं पुनः अग्रे आगच्छति। तस्मिन् सन्दर्भे इतोपि तस्य अधिकं विवरणम् अहं करिष्यामि। इदानीं तावत् ईप्सिततम इत्येव भवन्तः चिन्तयन्तु। स्पृहेरीप्सितसूत्रे तत्र इतोपि तत्र अधिकं विवरणं तस्मिन् विषये भविष्यति। तस्मात् इदानीम् ईप्सिततमपग्रहणस्य प्रयोजनमेतदस्ति यत्र ईप्सितद्वयं भवति, अर्थात् पयः इदानीं प्रत्युदाहरणवाक्यम् इव यत्र तत्र किमस्ति, तत्र पयः अपि अस्ति, ओदनमपि अस्ति। तत्र कस्यचित् वीडियो ओन् अस्ति, लघुबालकाः अपि मम मुखं पश्यन्ति इति मन्ये दृष्ट्वा बालकान् मम मुखं न दर्शयतु, कदाचित् भीताः भवन्ति। अभिधानं च तत्र पश्यतु, क्षम्यताम्, पश्यतु अत्र पश्यामः। तमग्रहणं किमिति, तमबन्तम् ईप्सितम् इत्येतत् किमर्थं, कर्तुरुद्देशं कर्म इत्येव अस्तु इति प्रश्नः। पयसा ओदनं भुङ्क्ते इति, पयसा मिश्रम् इत्यर्थः। एतावत् मया एतत् सर्वं मया प्रतिपादितं। तर्हि अन्ततो गत्वा वयम् एतस्य पश्यतु, अतः तत्र पयसः गुणत्वेन ओदनस्य तत्संस्कार्यतया ओदनस्यैव ईप्सिततमत्वं, न तु पयसः अपि। तस्यापि ओदन एव ईप्सिततमः, गुणेषु अस्य नानुरोधः इति भावः। इतोपि तत्र चर्चाः सन्ति महाभाष्ये, परन्तु तं विषयं वयम् इदानीम् अस्मिन् स्तरे एतावत् पर्याप्तम्। अस्मिन् अवसरे एतावत् पर्याप्तम् अस्ति। एतावत् तत्र तमप् इति विषये एतावत् अहम् अत्र तावत् विवरणमस्ति। इत्युक्ते यत्र ईप्सितद्वयं भवति तत्र ईप्सिततमस्यैव तत्र किं भवेत्, कर्मसंज्ञा भवेत् इति तस्य कथनस्य आशयः। अधिकविवरणं स्पृहेरीप्सितः इति सूत्रे भवति। इदानीं वयं पश्यामः, एकं सूत्रमस्ति। किं सूत्रमस्ति पश्यतु। अधिशींस्तासां कर्म इति एकं सूत्रमस्ति। एतत् सूत्रमस्ति अधिशींस्तासां कर्म इति सूत्रमस्ति। सूत्रसङ्ख्या अस्ति 1446 इति सूत्रसङ्ख्या अस्ति। कर्तुरीप्सिततमं कर्म इति सूत्रमस्ति 1449। दृष्पश्यतु, एतस्य सूत्रसङ्ख्या अस्ति 1449 इति अस्ति। अतिशींस्तासां कर्म इत्यत्र सूत्रमस्ति 46 इति सूत्रमस्ति। प्रश्नः एषः, कर्तुरीप्सिततमं कर्म इति सूत्रमस्ति खलु, तत्र कर्म इति पदं किमर्थं स्वतन्त्रतया तत्र प्रयुक्तम् इति प्रश्नः। कारणं प्रश्नस्य, सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र इति एक कामन् टेक्निक् पाणिनिना सर्वत्र प्रयुक्तः अस्ति। सर्वेषु तत्र किम् अस्ति, सर्वेषां पदानां प्रयोगः नास्ति। तदाधारेणैव तस्य सिमिट्रि अस्ति, तस्य निर्माणं, सूत्राणां रचना तादृशी अस्ति। अर्थात् तत्सम्बन्धी विषयाः मिलित्वा गच्छति। वैयाकरणसिद्धान्तकौमुदी इव नास्ति। वैयाकरणसिद्धान्तकौमुदी भिन्नप्रकारेण प्रतिपादयति। तर्हि बहुशः वयं जानीमः, यदा उपदेशे अज अनुनासिक इत् इति सूत्रमस्ति। उपदेशे अच् अनुनासिक इत् इति इत्संज्ञा भवति। एकत्रैव इत् इति शब्दस्य प्रयोगः अस्ति। तदनन्तरं पुनः हलन्त्यम् इति सूत्रमस्ति। तत्र इत् इति उपदेशे अच् अनुनासिक इत् इति सूत्रात् अनुवर्तते। चुटु इति सूत्रमस्ति, तत्रापि इत् ततः अनुवर्तते। चुटु इत् इति विशेषतया इत् ग्रहणं न कृतमस्ति। शप्रत्ययस्य इति सूत्रमस्ति। एवं भिन्न भिन्न आदिर्निटुडवः इति सूत्रमस्ति। सर्वत्र इत्संज्ञा विधायकसूत्राणि
परन्तु इत् इति शब्दः एकस्मिन्नेव सूत्रे अस्ति, उपदेशे अच् अनुनासिक इत् इति सूत्रे। अन्यत्र सर्वत्र इत् इति पदस्य अनुवृत्तिः भवति। तर्हि विषयः एषः अस्ति, अतिशीक्ष्तासां कर्म इत्यत्र कर्म इति पदम् अस्ति। तत् 46 सूत्रमस्ति। इदं सूत्रं 49 अस्ति। तर्हि अस्मिन् सूत्रे कर्म इति पदम् अधिशीक्ष्तासां कर्म इति सूत्रात् अनुवर्तयितुं शक्यमासीत्। रैट्? अनुवर्तनं कर्तुं शक्यते स्म। तर्हि अनुवर्तनं न कृत्वा आचार्यः तत्र कर्तुरीप्सिततमं कर्म इति कर्म शब्दस्य पुनः ग्रहणं कृतवान्। तत् किमर्थम् इति प्रश्नः। तद् व्यर्थमस्ति खलु, तर्हि एवं तस्य आवश्यकता अस्ति वा इति प्रश्नः। तदेव तत्र पश्यतु, कर्म इति अनुवृत्तौ पुनः कर्मग्रहणं किमर्थम् इति प्रश्नः। कर्म इति अनुवृत्तौ अनुवर्तं कर्तुं शक्यमासीत्। कुतः? अधिशीक्ष्तासां कर्म इति सूत्रात् कर्म इति अनुवृत्तिं कर्तुं शक्यमासीत्। पुनः किमर्थम् अस्मिन् सूत्रे कर्मग्रहणं कृतम् इत्यस्य उत्तरमुक्तम् आधारनिवृत्त्यर्थम् इति। अधिशीक्ष्तासां कर्म इति सूत्रे यत् कर्म अस्ति तत् आधारकर्म अस्ति। कर्मणः भिन्न भिन्न अर्थे कर्म भवति। इदानीम् ईप्सिततम कर्ममस्ति। ईप्सिततमं कर्म इदानीम् अत्र प्रयुज्यते। अनीप्सिततम कर्म अपि अस्ति। अन्यन्तस्य ण्यन्तुः तत्र अन्यन्तप्रयोगस्य ण्यन्तप्रयोगे तत्र ण्यन्तकर्ता कर्म भवति, अन्यन्तकर्ता कर्म भवति इति अपि कर्म अस्ति। बहुप्रकार कर्म भवति। तर्हि तादृश एक कर्म अस्ति अधिशीक्ष्तासां कर्म इति सूत्रे विष्णुः वैकुण्ठम् अधिशेते इति तत्र उदाहरणं। तत् पठामः वयम् अग्रे। तत्र एवमस्ति, तत्र यत् कर्म अस्ति तद् आधारकर्म अस्ति, न तु ईप्सिततम कर्म। यदि अनुवृत्ति करोति तर्हि किं भवति? तत्र आधारेण सहैव सः कर्मशब्दः भवति। अत्र कर्मबोधं भवति। तत्र अर्थः आधारार्थः अस्ति कर्मणः तत्र। तर्हि केवलं कर्मपदम् आधारार्थं विहाय आनेतुं न शक्यते, तथा नियमः नास्ति। तत्र आधारकर्म इति तस्य अर्थः। तर्हि तत् पदं वयम् अत्र आनयामः, तर्हि आधारः अत्र भवति। तर्हि किं भवति? गेहं प्रविशति इत्यत्रैव कर्तुरीप्सितमं कर्म इत्यनेन कर्मसंज्ञा भवति। यदा तत्र सूदः ओदनं पचति इत्यत्र कर्मसंज्ञा न भवति। यत्र यत्र आधारः भवति तत्रैव कर्तुरीप्सितमम् आधारकर्म भवति, न तु अन्य ईप्सिततमं कर्म न भवति। तर्हि आधारत्वमपि अत्र आगच्छति। तेन कारणेन तद् निवृत्त्यर्थं तस्य स्पष्टता अधिशीक्ष्तासां कर्म इति सूत्रं वयं पठामः तत्र भवति। तर्हि कर्मग्रहणम् अर्थात् कर्म इत्यनुवृत्तौ पुनः कर्मग्रहणं किं निमित्तम्? आधारनिवृत्त्यर्थम्। अधिशीक्ष्तासां कर्म इति सूत्रे तत्र किमस्ति? तत्र यत् कर्म अस्ति तत् कर्म कीदृशमस्ति? तत्र कर्म तत्र आधारकर्म अस्ति। यदि आधारार्थमपि अत्र आयाति तर्हि किं कः दोषः भवति? पश्यतु, अन्यथा यदि कर्म अनुवृत्तौ सति गेहं प्रविशति इत्यत्रैव कर्मसंज्ञा स्यात्। अत्र पश्यतु, देवदत्तः गेहं प्रविशति। देवदत्तः गेहं प्रविशति इत्यत्र गेहम् इति कीदृशकर्म अस्ति? तत्र आधारकर्म अस्ति। कारणं प्रवेशस्य आधारः अस्ति गेहं। तत्र आधारकर्म अस्ति। रामः विद्यालयं गच्छति। रामः विद्यालयं गच्छति इति प्रयोगः अस्ति। तत्र कीदृशकर्म भवति? तत्सर्वम् आधारत्वम् आयाति तत्र। तर्हि तस्मिन् विषये वयम् अन्यत्र पुनः प्रतिपादयामः। तर्हि तस्मात् तादृश आधारनिवृत्त्यर्थम् अत्र किमस्ति? अधिशीक्ष्तासां कर्म इति सूत्रात् कर्म इति अनुवर्तयितुं शक्यमासीत्, तथापि आचार्यः तन्न कृत्वा कर्मशब्दस्य पुनः ग्रहणं कृतवान् अस्मिन् सूत्रे इति तस्य आशयः। एवम् अस्मिन् सूत्रे पदत्रयस्यापि
तत्र विवरणं जातम्। अर्थात् कर्तुः इति किमर्थम्, ईप्सिततमम् इति किमर्थं, कर्म इति किमर्थं। कर्म इति किमर्थम् इत्युक्ते अनुवृत्तौ सति पुनः किमर्थं प्रयोगः इति एवं त्रयाणामपि पदानाम् अत्र दलप्रयोजनं प्रतिपाद्य त्रयाणामपि पदानां तस्य प्रत्युदाहरणमपि आचार्येण अत्र दर्शितमस्ति इति अहं पश्यामि। कर्तुरीप्सिततमं कर्म इति सूत्रस्य विवरणं तद्दिनद्वयेन आरब्धविषयः अस्ति। इदानीं वयम् एतावत् पर्याप्तमस्ति विवरणम् इति अहं पश्यामि। तेन सह अद्यतनवर्गस्य किञ्चित् निमिषत्रयम् अग्रे गतं, परन्तु वयम् अत्र इदानीं तिष्ठामः। एका सूचना तु अस्ति, तद् शान्तिमन्त्रानन्तरं सूचयिष्यामि। शान्तिमन्त्रेण अलं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।